नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। अखंडम सच्चिदानंदम वंदेहम योखिलम जगत चरीकर्ति बरी भर्ति संजरी हर्ति लीलया वाक्यकारं वररुचिम भाष्यकारं पतंजलिम पाणिनिं सूत्रकारंच प्रणतोस्मि मुनित्रयम्। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रुत्वा प्रणमामि मुहुर्मुहुः। नमः श्री यतिराजाय विवेकानंदसूरये सच्चित् सुखस्वरूपाय स्वामिने तापहारिणे। नमः सर्वेभ्यः। अत्र वर्गे समेषां हार्दं स्वागतं व्याहरामः। श्रूयते? आम महोदय श्रूयते। आम महोदय श्रूयते। अस्माभिः गत सत्रे नानार्थकत्वम् अथवा नानार्थत्वं किं भवति इति चिन्तितम्। तत्र नानार्थबोधकत्वं न नानार्थकत्वम् अपितु अननुगत नानाधर्मावच्छिन्न बोधकत्वम्। अननुगत नानाधर्मावच्छिन्न शक्यता निरूपित शक्ततावत्वम् नानार्थत्वम् इति अस्माभिः लक्षणं कृतं। ततश्च धातूनां नानार्थत्वं नास्ति। कुतः? तत्र अननुगत नानाधर्मावच्छिन्न वाचकत्वं नास्ति। कुतः? अस्माभिः कस्यचित् अनुगमकस्य धर्मस्य कल्पना कृता। स च धर्मः कः? तर्हि एकः धर्मः अस्ति फलानुकूल विक्लित्यादि जनकतावच्छेदकत्वं। फल जनकतावच्छेदकत्वं विक्लित्यादि फल जनकतावच्छेदकत्वम् इति धर्मस्य कल्पना कृता। अयं धर्मः अनुगमक धर्मः अस्ति। कथं? विक्लित्तिजनकः फूत्कारः अस्ति, अधिश्रयणम् अस्ति, अधः श्रयणम् अस्ति। त्रिषु अपि एकत्र फूत्कारत्वम् अस्ति, अपरत्र अधिश्रयणत्वम् अस्ति, अपरत्र च अधः श्रयणत्वम् अस्ति। तस्मात्
विक्लित्ति जनकतावच्छेदकम् अस्ति फूत्कारत्वम् अधः संतापनत्वम् अधिश्रेणत्वं च। तस्मात् त्रिषु अपि धर्मेषु विक्लित्ति जनकतावच्छेदकत्वम् अस्ति। अतः विक्लित्ति जनकतावच्छेदकत्वम् इति अयं धर्मः फूत्कारत्वादीनां नानाधर्माणाम् अनुगमकः धर्मः अस्ति। तस्मात् अनुगत नाना धर्मावच्छिन्नाः ये फूत्कारादयः सन्ति तेषां वाचकः पचादिः धातुः अस्ति। अतः तत्र न नानार्थकत्वम् इति कल्पितम्। अथवा वक्तृबुद्धिः एव अत्र अनुगमिका अस्ति इति अस्माभिः चिन्तितम्। फूत्कारत्वे अधः संतापनत्वे अधिश्रेणत्वे वक्तृबुद्धिः केन संबंधेन अस्ति तर्हि स्वविषयतावच्छेदकत्व संबंधेन अस्ति। फूत्कारत्वे अधः संतापनत्वे अधिश्रेणत्वे च वक्तृबुद्धि स्वविषयतावच्छेदकत्व संबंधेन विद्यते। कथं तर्हि पश्यन्तु। स्वं वक्तृबुद्धिः तस्याः विषयाः फूत्कारादयः। तस्मात् वक्तृबुद्धि विषयता फूत्कारादिषु अस्ति। विषयतावच्छेदकं किं तर्हि फूत्कारत्वम् अधः संतापनत्वम् अधिश्रेणत्वं च। तस्मात् वक्तृबुद्धि विषयतावच्छेदकम् अस्ति फूत्कारत्वादिकम्। अतः तत्र फूत्कारत्वादौ वक्तृबुद्धि विषयतावच्छेदकत्वं विद्यते। अतः स्वविषयतावच्छेदकत्व संबंधेन वक्तृबुद्धिः फूत्कारत्वादीनाम् अनुगमिका विद्यते। अतः फूत्कारत्वादयाः अनुगताः सन्ति, अननुगताः न सन्ति। अथवा वक्तृबुद्धि विषयतावच्छेदकत्वम् एव अनुगमक धर्मः अस्ति। वक्तृबुद्धि विषयतावच्छेदकत्वम्। वक्तृबुद्धि विषयता फूत्कारादौ अस्ति। वक्तृबुद्धि विषयतावच्छेदकाः फूत्कारत्वादयः सन्ति। तस्मात् फूत्कारत्वादौ वक्तृबुद्धि विषयतावच्छेदकत्वम् अस्ति। अतः फूत्कारत्वादयाः वक्तृबुद्धि विषयतावच्छेदकत्वेन अनुगताः सन्ति। अतः पचादि धातौ अनुगत नाना धर्मावच्छिन्न वाचकत्वं विद्यते। तस्मात् न नानार्थत्वम् इति समाधानम् अस्माभिः पठितम्। अधुना एकः प्रश्नः आगच्छति। यदि नाना व्यापाराणां वाचकः धातुः अस्ति चेत् भाष्ये एका क्रिया इति व्यवहारः कृतः। स्वरूपाणाम् एकशेष एक विभक्तौ इति सूत्रस्य भाष्ये एका क्रिया इति व्यवहारः कृतः। तस्य व्यवहारस्य असंगति। यतोहि अधुना तु नाना क्रिया अस्ति। फूत्कारादि रूपा अधिश्रेणादि रूपा नाना क्रिया अस्ति। तर्हि क्रियायाम् एकत्व व्यवहारः कुतः? तर्हि तस्य समाधानं वदति ग्रंथकारः। आख्याते क्रियैकत्व व्यवस्थापि अवच्छेदक बुद्धि विशेषैक्यम् आदाय। वस्तुतः क्रिया तु नाना अस्ति, किंतु क्रियायाः अवच्छेदिकाया बुद्धि अस्ति, सा एका विद्यते। अतः क्रिया एका इति व्यवहारः भाष्यकृतभिः कृतः। अयं च पक्षः अनन्तरं वाक्यपदीये अपि वर्तते। उक्तं च वाक्यपदीये गुणभूतैः अवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते। गुणभूतैः अवयवैः
गुणभूतैः अधिश्रयणादिभिः अवयवैः क्रमजन्मनाम् इत्युक्ते क्रमिकोत्पत्तिभाजां व्यापाराणां यः समूहः अस्ति सा क्रिया इति व्यवदिश्यते। यद्यपि व्यापाराः उत्पत्ति विनाशशालिनः सन्ति, तस्मात् तेषां समूहः न संभवति, तथापि बुद्ध्या तत्र समूहस्य कल्पना क्रियते। बुद्धि च एका एव अस्ति, तस्मात् एका क्रिया इति व्यवहारः भवति इति वाक्यपदीये वर्णितम् अस्ति। भवद्भिः अपि क्रिया स्वरूप निरूपणे इदं पठितं स्यात्, अतः अत्र अधिकं मया नुच्यते। एवं फल व्यापारयोः धातुः इति ग्रंथस्य आशयः अस्माभिः पठितः। अधुना आश्रये तु तिङः स्मृताः इति वयं चिन्तयामः। प्राचीनानां वैयाकरणानां मते फल निरूपिता व्यापार निरूपिता च धातौ पृथक शक्ति अस्ति, अथवा पृथक उपस्थिति प्रयोजिका खंडशः शक्तिः अस्ति। एवं च फलं व्यापारः इति उभौ अपि धातुवाच्यौ उभयोः पृथक पृथक उपस्थितिः भवति इति प्राचीनानां मतं मया प्रतिपादितम्। अधुना आश्रये तु तिङः स्मृताः इति अंशं वयं विचारयामः। आश्रये इत्यत्र पूर्वतः फलव्यापारयोः इत्यस्य संबंधः क्रियते, तेन फलाश्रये व्यापाराश्रये च तिङः स्मृताः, अर्थात् फलाश्रयस्य व्यापाराश्रयस्य च वाचकाः तिङः भवन्ति इति अस्य अंशस्य अर्थः। अत्र आश्रय मात्रे इति नार्थः। आश्रयस्य वाचकाः तिङः सन्ति, किन्तु आश्रय मात्रस्य इति नार्थः। तस्मात् अत्र संख्यायाः, कालस्य, भावस्य च ग्रहणं कर्तव्यम्। तस्मात् आश्रयस्य इत्युक्ते फलाश्रयस्य व्यापाराश्रयस्य एकत्वादि संख्यायाः वर्तमानादि कालस्य भावस्य च वाचकाः तिङ् प्रत्ययाः भवन्ति इति अस्य अंशस्य अभिप्रायः। तेन कर्तृ कर्म भाव संख्या कालाः तिङां वाच्याः इति पक्षः समायाति। इदमेव च वैयाकरणानां मतमस्ति। ध्वनिः सम्यक्तया श्रूयते? आम् महोदय। पुनः तर्हि भट्टोजी दीक्षितैः कारिकायाम् आश्रये तु तिङः स्मृताः इत्येव उक्तमस्ति, अन्ये अर्थाः नोक्ताः। तर्हि टीकाकृद्भिः एवं प्रोक्तमस्ति यत् आश्रय विषये एव परस्परं विवादाः सन्ति। समेषां वैयाकरणानां, नैयायिकानां, मीमांसकानां च मते तिङः संख्या अर्थः अस्ति, तत्र विवादः नास्ति। कालोपि अर्थः अस्ति, तत्रापि न विवादः। पुनः भावः अपि वाच्यः अस्ति, तत्रापि विवादः नास्ति। किन्तु कर्ता अपि तिङ्वाच्यः अस्ति, कर्म अपि तिङ्वाच्यम् अस्ति इत्यस्मिन् एव अंशे विवादः अस्ति। अतः यस्मिन् अंशे विवादः तस्यैव उल्लेखः आचार्येण भट्टोजी दीक्षितेन कृतम्। किन्तु तिङ्वाच्यास्तु कर्तृ कर्म भाव संख्या कालाः एते
पंच भवन्ति। आश्रये तु तिङः स्मृताः इति। एवं ग्रन्थः अस्ति, धात्वर्थं निरूप्य तिङर्थम् आह, फलाश्रये व्यापाराश्रये च इत्यर्थः। तत्र फलाश्रयः कर्म भवति, व्यापाराश्रयः कर्ता भवति। कर्तुरीप्सित तमं कर्म इति सूत्रेण फलाश्रयस्य कर्म संज्ञा क्रियते, तस्मात् कर्म नाम फलाश्रयः। पुनः व्यापाराश्रयस्य कर्तृ संज्ञा स्वतंत्रः कर्ता इति सूत्रेण क्रियते, तस्मात् कर्ता व्यापाराश्रयः भवति। तत्र फलव्यापारयोः धातुलभ्यत्वात्, फलव्यापारयोः लाभस्तु धातुना एव भवति, अतः न तिङः तदंशे शक्तिः। फल विशिष्ट आश्रये तिङः शक्तिः नास्ति, व्यापार विशिष्ट आश्रये तिङः शक्तिः नास्ति, अपितु आश्रये तिङः शक्तिः अस्ति। यतोहि न्यायः अस्ति अनन्य लभ्यो हि शब्दार्थः, यः अन्येन न लभ्यते सः शब्दस्य अर्थः भवति। फलव्यापारयोः लाभः तु धातुना भवति, तस्मात् फलाश्रये न शक्तिः अपितु आश्रये शक्तिः अस्ति। तत्र फलव्यापारयोः धातुलभ्यत्वात् न तिङस्तदंशे शक्तिः अन्य लभ्यत्वात्, तस्मात् तिङां शक्यः कः अस्ति तुहिनः? महोदय, तिङां शक्यः कः? कर्तृकर्म भावः संख्याकालः। अधुना आश्रयः इति पक्षम् आदाय वदतु। तर्हि तिङ शक्यः कः अस्ति? व्यापाराश्रयः, फलाश्रयः, भावः, संख्या, कालः। अस्तु, आश्रयः अस्ति न वा? अस्ति। तर्हि तिङ पद शक्यः अस्ति आश्रयः। तर्हि शक्यता कुत्र? आश्रये। आश्रये। शक्यतावच्छेदकं च आश्रयत्वम् अस्ति। शक्यतावच्छेदकं किम् अस्ति? आश्रयत्वम्। आश्रयत्वं शक्यतावच्छेदकम् अस्ति। आश्रयत्वं किम्? तर्हि आश्रयत्वं तत्तत् शक्ति विशेष रूपम् अस्ति। आश्रयत्वं किम् अस्ति? तत्तत् शक्ति विशेष रूपम्। विशेष रूपम्। तत्तत् शक्ति इत्युक्ते कर्तृत्व शक्ति रूपम्, कर्मत्व शक्ति रूपम्। तत्र एकः पक्षः अस्ति शक्तिः कारकं, पुनः शक्तिमत् कारकम्। तत्र कर्ता कर्तृत्व शक्तिमान कर्ता भवति, कर्मत्व शक्तिमान कर्म भवति, करणत्व शक्तिमान करणं भवति, संप्रदानत्व शक्तिमान संप्रदानं भवति। एवं षट् कारकाणि यथा सन्ति तथैव षट् शक्तयः सन्ति। तस्मात् तिङः अर्थः यदि कर्म, तर्हि शक्यमस्ति कर्म, तर्हि शक्यतावच्छेदकं किं? कर्मत्वम्। तथैव यदि शक्यः आश्रयः अस्ति, आश्रयः, तस्मात् शक्यतावच्छेदकम् अस्ति आश्रयत्वं। तच्च आश्रयत्वं किं रूपम् अस्ति? तर्हि शक्ति रूपम् अस्ति। कर्तृत्व शक्ति रूपम् अस्ति, अथ च कर्मत्व शक्ति रूपम् अस्ति। यत्र तिङा व्यापाराश्रयस्य प्रतीतिः भवति तत्र आश्रयत्वं कर्तृत्व रूपम् अस्ति। यत्र च तिङा फलाश्रयस्य प्रतीतिः भवति तत्र आश्रयत्वं कर्मत्व रूपम् अस्ति। कुत्र तिङा व्यापाराश्रयस्य बोधः, कुत्र च फलाश्रयस्य बोधः इति अग्रे वदिष्यति। एवं च आश्रयः शक्यः अस्ति, आश्रयत्वं शक्यतावच्छेदकम् अस्ति, आश्रयत्वं च अत्र कर्तृत्व रूपं कर्मत्व रूपं च अस्ति। शक्यतावच्छेदकं च आश्रयत्वं तत्तत् शक्ति विशेष रूपम् इति सुवर्थ निर्णये वक्ष्यते। एवं आख्यात विषये वैयाकरणानां विचारः अस्ति, किन्तु अत्र
नैयायिकानां मतभेदः अस्ति। नैयायिकाः वदन्ति आख्यातस्य अर्थः आश्रयः अथवा कर्ता इति ते न स्वीकुर्वन्ति। ते वदन्ति अस्मिन् पक्षे गौरवम् अस्ति। किमस्ति? गौरवमस्ति। गौरवम् अस्ति। कथं गौरवम्? तर्हि यदि भवन्तः न्यायसिद्धान्तमुक्तावलीं पठन्ति, तत्र शब्दखण्डे एवं तैः उक्तमस्ति, धातु प्रकृति प्रत्ययादीनां शक्तिग्रहः व्याकरणात् भवति। व्याकरणात् शक्तिग्रहः भवति इति ते वदन्ति, किन्तु सति बाधके क्वचित् त्यजन्ति, व्याकरण मतं बहुत्र ते त्यजन्ति। यथा तैः उक्तं वैयाकरणाः वदन्ति तिङां कर्तरि शक्ति अस्ति, कर्मणि शक्ति अस्ति, तत् ते न स्वीकुर्वन्ति। ते वदन्ति तिङां कृतौ फले च शक्तिः अस्ति। तिङां कुत्र शक्तिः अस्ति? कृतौ फले च। फले च। चैत्रः पचति यत्र तिङ् प्रत्ययाः कर्तरि भवन्ति, तत्र तिङां कृतौ शक्तिः। यत्र च तिङ् प्रत्ययाः कर्मणि भवन्ति, तत्र तिङां फले शक्तिः। पुनः भावे यत्र भवन्ति तत्र तु भावे एव शक्तिः अस्ति इति ते वदन्ति। कुतः? तर्हि ते वदन्ति वैयाकरणानां मते गौरवम् अस्ति। किमस्ति? गौरवम्। किं गौरवम्? तर्हि ते वदन्ति यदि शक्यः कर्ता अस्ति, तर्हि शक्यतावच्छेदकं भविष्यति कर्तृत्वम्। शक्यतावच्छेदकं किं भविष्यति? कर्तृत्वम्। कर्तृत्वम्। तथैव शक्यः यदि कर्म, तर्हि शक्यतावच्छेदकं भविष्यति फलाश्रयत्वम्। शक्यतावच्छेदकं किं भविष्यति? फलाश्रयत्वम्। तत्र कर्तृत्वम् इत्यस्य अर्थः कः? तर्हि कर्तृत्वं नाम कृतिः। पुनः कर्मत्वम् इत्यस्य अर्थः कः? तर्हि कर्मत्वं नाम फलम्। कथं? तर्हि ते वदन्ति कर्ता इत्युक्ते कृतिमान्। कर्ता कः भवति? कृतिमान्। कृतिमान् कर्ता भवति न वा? आम्। आम भवति। अथवा व्यापारवान्, व्यापारवान् वा कर्ता भवति। तर्हि यदि कर्ता अस्ति कृतिमान्, तर्हि कर्तृत्वं किं भविष्यति? कृत्रिमत्वम्। कृतिमत्वं। कृतिमत्वं नाम कृतिः। कथं? भावप्रत्ययः यदा भवति तदा विशेषणीभूतस्यैव अर्थस्य प्रतीतिः भवति। यथा पश्यन्तु, घटः इति उच्यते चेत् कस्य बोधः भवति? घटत्ववतः बोधः भवति न वा? आम्। घटः इत्युक्ते घटत्ववान्। घटम् आनय इति उच्यमाने सति घटत्ववतः आनयनं भवति न वा? तो हि नः। आम्। तस्मात् घटः इदं तु घटत्ववतः बोधकम् अस्ति, किन्तु यदा घटत्वम् इति उच्यते तदा कस्य बोधः भवति? घटत्वम् इति यदा उक्तं तदा घटस्य बोधः भवति वा? न भवति। घटत्ववति यद् विशेषणम् अस्ति घटत्वं, तस्यैव प्रतीतिः भवति। विशेष्य भूतस्य अर्थस्य तत्र भानं न भवति। न भवति। तथैव कर्ता अस्ति कृतिमत्। तर्हि यदि कृतिमत् इत्यत्र विशेषणं किम् अस्ति? कृति। कृतिः। अतः यदा वयं कर्तृत्वं वदिष्यामः तर्हि कर्तृत्वं नाम कृतिः। कर्तृपदार्थे यः विशेषणीभूतः अर्थः स एव भावप्रत्ययेन उच्यते। तर्हि कर्तृत्वं नाम कृतिः। कृतिः। तथैव कर्म भवति फलवत्
तर्हि कर्मत्वं नाम किम्? फलवत्वं फलम् फलवत्वं। फलवत्वं नाम फलम्। फलम्। अतः अधुना कर्तृत्वम् इत्यस्य अर्थः कृतिमत्वम् इति न वक्तव्यम्। कर्तृत्वं नाम कृतिः, कर्मत्वं नाम फलम्। फलम्। तर्हि तैः एवम् उक्तं यत् यदि वाच्यः अथवा शक्यः कर्ता अस्ति तर्हि शक्यतावच्छेदकं भविष्यति कृतिः। कृतयस्तु अनन्ताः सन्ति। कृतयः अनन्ताः सन्ति। अनन्ताः सन्ति। तस्मात् अनंत शक्यतावच्छेदकानां कल्पना कर्तव्या भविष्यति। अनंत अनंत अनंतासु कृतिषु शक्यतावच्छेदकत्वं कल्पनीयं भविष्यति न वा? भविष्यति। एवमेव फलवद् यदि शक्यमस्ति, कर्म यदि शक्यमस्ति तर्हि शक्यतावच्छेदकं भविष्यति फलम्। फलमपि नाना अस्ति। तस्मात् नाना फलेषु शक्यतावच्छेदकं कल्पनीयं भविष्यति। अतः ते वदन्ति यदि वयं वैयाकरणानां मतं स्वीकुर्मः अतः गौरवम् अस्ति। तस्मात् ते वदन्ति अस्माकं मते तु आख्यातस्य कृतौ फले च शक्तिः। आख्यातस्य कुत्र शक्तिः? फले कृतौ फले च। तो फले च। यदा कृतौ शक्तिः अंगीक्रियते तदा शक्या भवति कृतिः। शक्यतावच्छेदकं किं भवति? तर्हि कृतित्वं भवति। कृतित्वं तु एकमस्ति, तच्च जातिरूपमस्ति। कृतित्वं किमस्ति? जातिरूपम्। जातिरूपमस्ति। तथैव शक्यमस्ति फलं, तर्हि शक्यतावच्छेदकं भविष्यति फलत्वं, तदपि एकमेव अस्ति, जातिरूपं च अस्ति। अतः नैयायिकानां मते शक्यतावच्छेदकम् एकं भवति, कृतित्वं वा फलत्वं वा। वैयाकरणानां मते तु शक्यतावच्छेदकृतं गौरवम् अस्ति। अतः ते आख्यात विषये वैयाकरणानां मतं न स्वीकुर्वन्ति। धात्वर्थ विषये वैयाकरणानां यत् मतमस्ति तत् नव्यैः नैयायिकैः स्वीक्रियते। ते अपि वदन्ति फले व्यापारे च धातूनां शक्तिः अस्ति। व्युत्पत्तिवादे एवं विचारः अस्ति, किन्तु आख्यातार्थ विषये मतभेदः अवश्यम् अस्ति। नैयायिकाः वदन्ति कर्तरि यदा प्रत्ययः भवति तदा तादृशस्य तिङः अर्थः कृतिः, कर्मणि यः तिङ् प्रत्ययः भवति तस्य अर्थः फलम् इति ते वदन्ति। तस्मात् तेषां नैयायिकानाम् एवं प्रश्नः अस्ति। तस्य कर्तानार्थः कुतः? गौरवात्। किं गौरवमस्ति? तर्हि ते प्रदर्शयन्ति तथा हि कर्तुः आख्यातवाच्यत्वे कर्तृत्वमेव शक्यतावच्छेदकं स्यात्। कर्तृत्वं च कृतिमत्वं व्यापारवत्वं च। तर्हि कृतिमत्वं कृतिः, व्यापारवत्वं व्यापारः। कृतेः व्यापारस्य च नानात्वेन शक्यतावच्छेदक नानात्वम् एव स्यात्। तथा च अननुगमः किं भवति? अननुगमः भवति। शक्यतावच्छेदकानां यदा अननुगमः भवति तर्हि शक्तेः अपि अननुगमः भवति। शक्तेः अपि अनुगमः भवति। अननुगमः भवति। तथा च अनन्तेषु शक्यतावच्छेदकत्वकल्पनायां गौरवम् इति नैयायिकानां प्रश्नः अस्ति। अतः ते वदन्ति आख्यातस्य कर्तानार्थः गौरवात्। प्रश्नः अवगतः? तुहिनः प्रश्नः ज्ञातः? ज्ञातः। किन्तु अयं प्रश्नः तथा उचितः नास्ति। कुतः? अस्माभिः उक्तमस्ति
शक्यतावच्छेदकं किम् अस्ति? शक्यतावच्छेदकम् आश्रयत्वम् अस्ति। शक्यतावच्छेदकं किम् अस्ति? आश्रयत्वम्। आश्रयत्वं। तद् अवश्यं कर्तृत्व रूपं कर्मत्व रूपम् अस्ति, किन्तु तद् अखण्डोपाधिः अस्ति। किमस्ति? अखण्डोपाधिः। अखण्डोपाधि रूपम् आश्रयत्वं शक्यतावच्छेदकम् अस्ति, तस्मात् तद् एकमेव अस्ति, नाना नास्ति, अतः न गौरवम्। कथम अखंडोपाधि रूपम अस्ति चेत गौरवम कुतः न भवति? तर्हि आदौ अखंडोपाधि कः भवति, सखंडोपाधि कः भवति इति किंचित् अस्माभिः चिन्तनीयम्। अत्र अयं प्रश्नः दीपिका व्याख्यायामपि अस्ति। तत्तत् शक्ति विशेष रूपम् इति एभिः अस्य प्रश्नस्य उत्तरं दत्तं। कर्तृत्व कर्मत्वात्मक शक्ति रूपम इत्यर्थः। सच शक्तिः अखंडोपाधिः। एतेन कृतित्व जातेः शक्यतावच्छेदकत्वे लाघवाल् लकाराणां कृतौ शक्तिः न तु कृत्याश्रय रूपे कर्तरि अनेकासु यत्नपदादिलप्यासु कृतिषु शक्यतावच्छेदकत्व कल्पने गौरवात् इति तार्किकोक्त दूषणम् अपास्तम्। कर्तरि शक्ति स्वीकारेपि कर्तृत्वस्य अखंडोपाधितया गौरव विरहात् अखंडोपाधि भूतानां कर्तृत्व कर्मत्वादि रूप कारकत्व व्याप्य धर्माणां शक्ति शब्देन ग्रहणम्। ते वदन्ति अस्माकं कर्तृत्वं कृति रूपं नास्ति, अस्माकं कर्तृत्वं कृति रूपं नास्ति, अपितु अखंडोपाधि रूपम् अस्ति। किमस्ति? अखंडोपाधि रूपम्। अखंडोपाधि रूपम् अस्ति। एवं च यथा जातिः एका भवति तथैव उपाधिः अपि एका एव भवति। अतः अस्माकं मते अपि कर्तृत्वम् एकमेव शक्यतावच्छेदकम् अस्ति, तथैव कर्मत्वम् एकमेव शक्यतावच्छेदकम् अस्ति। तच्च कर्तृत्वं सकल कर्तृषु विद्यते, कर्मत्वं च सकल कर्मसु एकमेव अस्ति। यथा सकल घटेषु एकमेव घटत्वम् अस्ति, तथैव अत्रापि कर्तृत्वम् अपि एकमेव अस्ति, कर्मत्वम् अपि एकमेव अस्ति, नाना नास्ति। कुतः? तद् अखंडोपाधिः अस्ति, सखंडोपाधिः नास्ति। सखंडोपाधि अंगीक्रियते चेत् दोषः अस्ति, किन्तु अस्माभिः अखंडोपाधि रूपं कर्तृत्वम् अंगीकृतम् अस्ति, ततश्च अत्र नानात्वं नास्ति। अवगतम्? अवगतम्। अधुना किञ्चित् वयं सखंडोपाधिः कः, अखंडोपाधिः कः इति वयं चिन्तयामः। कश्चित् ग्रन्थः अस्ति नव्य न्याय भाषा प्रदीपः, तत्र एवं दत्तमस्ति। धर्मः कश्चित् भवति इति ज्ञायते न वा? धर्मः तो ही नः। आम् महोदय। तर्हि रूपवती कः धर्मः भवति? रूपं। रूपं। रूपे कः धर्मः? रूपत्वं। रूपत्वम्। एवम् अस्ति, यः तिष्ठति स एव धर्मः। धर्मः इत्युक्ते विशेषणम्, धर्मः इत्युक्ते विशेषणं। विशेषणमेव। ततश्च आचार्यः तत्र लिखति धर्मश्च प्रथमतः द्विविधः जातिः उपाधिश्च। धर्मः कुत्रचित् जातिरूपः भवति, कुत्रचित् उपाधिरूपः भवति। यथा घटवत् भूतलम्, घटवत् भूतलम्। अत्र घटः धर्मः अस्ति अथवा धर्मी अस्ति? धर्मः। भूतलस्य धर्मः घटः। भूतलस्य धर्मः घटः अस्ति। तथैव भूतलत्वम् अपि धर्मः अस्ति, भूतलत्वम् अपि धर्मः अस्ति न वा?
अस्ति। किंतु भूतलत्वं जातिः अस्ति, घटः जातिः नास्ति, उपाधिः अस्ति। एवमेव रूपवान घटः, रूपवान घटः घटः। अत्र घटस्य धर्मः घटत्वमपि अस्ति, पुनः रूपमपि अस्ति। रूपमपि घटे विद्यते न वा? विद्यते। तथैव घटत्वमपि घटे अस्ति। तस्मात् घटत्वमपि घटस्य धर्मः अस्ति, पुनः रूपमपि घटस्य धर्मः अस्ति। तत्र घटत्वं जातिरूपम् अस्ति, रूपम् उपाधिरूपम् अस्ति। अस्ति न वा? अस्ति। प्रथम धर्मश्च प्रथमतः द्विविधः, जातिः उपाधिश्च। एवमेव पश्यन्तु, कति द्रव्याणि सन्ति? 9 द्रव्याणि। 9 द्रव्याणि। तत्र द्रव्यत्वं जातिः अस्ति अथवा उपाधिः अस्ति? जातिः अस्ति। हाँ, द्रव्यत्वं जातिः अस्ति। यतोहि नित्यत्वे सति अनेक समवेतत्वं तत्र विद्यते। किन्तु आकाशत्वं उपाधिः अस्ति। आकाशत्वं उपाधिः अस्ति। कुतः? यद्यपि आकाशत्वे नित्यत्वं तु अस्ति, किन्तु अनेक समवेतत्वं नास्ति। एवमेव कालत्वमपि किम् अस्ति? उपाधिः अस्ति। उपाधिः अस्ति। कुतः? तत्र अनेक समवेतत्वं नास्ति। तथैव दिक्त्वमपि उपाधिः अस्ति। एवं केचन धर्माः जातिरूपाः भवन्ति, केचन धर्माः उपाधिरूपाः भवन्ति। पुनः त्वा प्रत्ययेनैव यत्र त्वा प्रत्ययः अस्ति तदानीमेव सः धर्मः इति मनसि न स्थापनीयम्। रूपवान् घटः इति उच्यते चेत् तत्र रूपं धर्मः अस्ति। रूपत्वम् इति वक्तव्यं तदानीमेव सः धर्मः इति कश्चित् नियमः नास्ति। धर्मः नाम विशेषणम्। अवगतम्? अवगतम्। धर्मश्च प्रथमतः द्विविधः, जातिः उपाधिश्चेति। येन परस्परं विभिन्न रूपाणामपि एक जातीय द्रव्याणाम् एक श्रेण्याम् अंतर्भावो भवति, सः धर्मः जातिः। यथा विभिन्न देशीयाः मनुष्याः विभिन्नाकार रूप स्वभावः अपि एकया मनुष्यत्व जात्या एक श्रेण्याम् अंतर्भाविताः। अवगतम? जाति का भवति या विभिन्नासु व्यक्तिषु तिष्ठति, तेषाम् अनुगामिका या भवति सा जातिः। यथा विभिन्नेषु मनुष्येषु एका एव जातिः अस्ति, मनुष्यत्व। जातिश्च न सामान्यं नाम कणादोक्तश्चतुर्थः पदार्थः। जातिः नाम सामान्यम्। अवगतम्? अवगतम्। जातेः लक्षणमस्ति नित्यत्वे सति अनेक समवेतत्वम्। जातिः नित्या भवति, एका भवति, अनेक समवेता च भवति। परस्परं भिन्नेषु अभिन्न प्रत्यय निमित्तस्य कारणं भवति। परस्परं मनुष्याः भिन्नाः सन्ति, किन्तु सर्वत्र अयमपि मनुष्यः अयमपि मनुष्यः इति एकाकाराया प्रतीतिः भवति, तस्याः कारणं मनुष्यत्वमेव अस्ति। उपाधि अपि पुनः सखंडोपाधि अखंडोपाधिश्चेति द्विविधा। उपाधि रूपः यः धर्मः अस्ति सः द्विविधा भवति, सखंडोपाधि रूपः अखंडोपाधि रूपश्च। तत्र सखंडोपाधिः कः? तर्हि खंडेन सह वर्तते इति सखंडः। यश्च अंशतो विभक्तुं शक्यते सः सखंडोपाधि धर्मः इति यावत्। यथा पश्यन्तु, पशुत्वं किमस्ति? पशुत्वं। तर्हि पशुत्वं नाम किम्? तर्हि वयं वदामः लोमबल्लाङ्गूलवत्वं। लोमबल्लाङ्गूलवत्वं।
तर्हि पशुत्वं किम् इति अस्माभिः वक्तुं शक्यते न वा? वक्तुं शक्यते। तर्हि पशुत्वस्य अंशाः सन्ति लोम लाङ्गूलादयः। तर्हि लोमबल लाङ्गूलवत्वं पशुत्वं, किन्तु घट आकाशत्वं किम्? तदपि सखण्डोपाधिः अस्ति, किन्तु घटत्वं नाम किम् इति केनापि उच्यते वा? घटत्वस्य परिभाषा वक्तुं शक्यते वा? न शक्यते। किन्तु पशुत्वस्य परिभाषा उच्यते। पशुत्वं नाम लोमबल लाङ्गूलवत्वं, तथा घटत्वं नोच्यते। घटत्वं किं? तर्हि घटस्य घटे विद्यमानः धर्मः एव घटत्वम् इति उच्यते। तत्र घटत्वाश्रयत्वम् एवं केनापि नोच्यते। तस्मात् घटत्वम् अखण्डम् अस्ति, पशुत्वं तु सखण्डम् अस्ति। अवगतम्? महोदय, हा। घटत्वं नाम कम्बुग्रीवादिमत्वम् इति वक्तुं शक्यते वा? न, घटत्वं नाम कम्बुग्रीवादिमत्वम् इति नास्ति। उभयोर्मध्ये भेदः अस्ति। घटत्वं जातिः अस्ति, कम्बुग्रीवादिमत्वं तु वस्तुतः घटस्य समानाधिकरणः धर्मविशेषः अस्ति, तस्य अवच्छेदकत्वम् अपि अतएव नाङ्गीक्रियते। समानाधिकरणः धर्म इत्येव वक्तुं शक्यते, तद् घटत्वस्य परिभाषा नास्ति। अवगतम्? महोदय, प्रवृत्तिनिमित्तं तु अत्र भिन्न एव भवति। कुत्र? घटत्वस्य प्रवृत्तिनिमित्तं घटत्वमेव, घटस्य प्रवृत्तिनिमित्तं घटत्वमेव। तत्र कम्बुग्रीवादिमत्वं तस्य प्रवृत्तिनिमित्तं भिन्नमेव भवति। तत्तु घटस्य प्रवृत्तिनिमित्तं नास्ति। आम् आम्, पृथगेव। पृथगेव। एवं पश्यन्तु, एवं रूपवान् अयम् इत्यत्र गुणात्मकं रूपं धर्मः अस्ति। रूपवान् अयम् इत्यत्र धर्मः कः अस्ति? रूपं। स च सखण्डोपाधिः अस्ति। रूपं किम् अस्ति? सखण्डोपाधिः। यतोहि रूपं नाम किं? तर्हि वयं वदामः रूपत्वजातेः आश्रयः एव रूपम् इति उच्यते न वा? रूपत्वं नाम किं? रूपं नाम किं? रूपत्वजातेः आश्रयः। आश्रयः। तस्मात् रूपं सखण्डोपाधिः अस्ति। यतोहि रूपम् इत्युक्ते रूपत्वजातेः आश्रयः। तत्र रूपत्वजातिः पुनः आश्रयः इति अंशद्वयम् अस्ति। तस्मात् यस्य उपाधेः परिभाषायाम् अंशाः भवितुमर्हन्ति सः उपाधिः सखण्डोपाधिः अस्ति। तथैव यदि कृतिः रूपः यः धर्मः अस्ति सः सखण्डः धर्मः अस्ति। यतोहि आख्यातवाच्यत्वं कृति आख्यातवाच्या कृतिः भवति। कृतिः का भवति? कृतेः लक्षणं पठितं यदा भवान् तर्कसंग्रहे कृतेः लक्षणं पठति चेत् कृतिः इत्यस्य परिभाषा अस्ति आख्यातवाच्या। तर्हि आख्यातः इति एकः अंशः, वाच्यः इति अपरः अंशः अस्ति न वा? अस्ति। अथवा यत्नवान्, यत्नत्ववान्, यत्नत्वजातेः आश्रयः भवति कृतिः। यत्नत्वजातेः आश्रयः भवति कृतिः। तस्मात् कृतिः यदि वयं शक्यतावच्छेदकम् इति स्वीकुर्मः तर्हि कृतिस्तु सखण्डोपाधिरूपा अस्ति, किन्तु अस्माभिः कर्तृत्वम् अङ्गीकृतम् अस्ति, तदपि अखण्डम् इति अस्माभिः उक्तम्। कर्तृत्वम् अस्माकम् अखण्डम् अस्ति। तद् एवं नास्ति कर्ता नाम कृतिमत्, ततश्च कर्तृत्वं नाम कृतिः, एवं नास्ति।
तदस्माकं मते अखंडम इति अस्माभिः अंगीक्रियते। अतः अखंडम यद् भवति तद् एकमेव भवति, नाना न भवति। अखंडोपाधि जातिवत् एका भवति। यदा जाति एकः भवति न वा, आम् घटत्वम् एकम् अस्ति न वा, आम् किंतु रूपम तु एकम नास्ति। रूपम तु नाना अस्ति। रूपवान् अयम् इत्यत्र यद्यपि रूपम उपाधि अस्ति, धर्मः अस्ति, किंतु एकः नास्ति। किंतु घटत्वं तु एकम् एव अस्ति। तस्मात् अखंडोपाधि जातिवत् भवति। ततश्च अखंडोपाधि यदा शक्यतावच्छेदक रूपेण अंगीक्रियते चेत तत्र नानात्वं न भवति। ततश्च रूपत्व जाति आश्रयश्चेति अंशद्वयम्। एवं च सखंडोपाधि कः भवति तर्हि यश्च अंशतो विभक्तुं शक्यते सः सखंडोपाधि धर्मः इति यावत्। यथा पशुत्वं, पुनः रूपवान् अयम् इत्यादौ रूपम, तथैव घटवत् भूतलम् इति उच्यते चेत् घटः अपि घटवत् भूतलम् इत्यत्र घटः धर्मः अस्ति न वा, अस्ति। तर्हि सः धर्मः जातिरूपः अस्ति अथवा उपाधिरूपः अस्ति? उपाधिरूपः। उपाधिरूपः अस्ति, जातिरूपः नास्ति। नास्ति। यतोहि तस्य नित्यत्वमपि नास्ति, अनेक समवेतत्वमपि नास्ति। अनेक समवेतत्वमपि नास्ति, एकत्वमपि नास्ति। तस्मात् जाति भिन्नः यः धर्मः सः उपाधिः। तस्मात् घटः उपाधिः अस्ति। पुनः सखंडोपाधि अथवा अखंडोपाधि? घटः अखंडोपाधि नास्ति, अपितु सखंडोपाधि अस्ति। यतोहि घटः कः तर्हि घटत्ववान्, घटत्वजातेः आश्रयः घटः इति उच्यते न वा? उच्यते। घटस्य अंशद्वयम् अस्ति, घटत्वजाति आश्रयश्च। तस्मात् घटः इति उच्यते चेत् घटः उपाधिः नास्ति इत्यपि मनसि स्थापनीयम्। किन्तु घटवत् भूतलम् इत्यत्र घटः उपाधिः अस्ति, पुनः सखंडोपाधिः अस्ति। अखंडोपाधिः कः तर्हि यस्य अंश विशेषो नास्ति, यथा मनुष्यत्व द्रव्यत्वादि जातिवत्। मनुष्यत्वं जातिः अस्ति, तस्य कश्चित् अंश विशेषः नास्ति। द्रव्यत्वं जातिः अस्ति, तस्य कश्चित् अंश विशेषः नास्ति। तथैव यः धर्मः भवति सः जाति भिन्नः तादृशः यः धर्मः भवति जातिवत्, सः किं भवति? अखंडोपाधिः भवति। यस्तु अंशतो विभक्तुं न शक्यते, अंशरहितत्वमेव यस्य स्वरूपम् अंगीक्रियते सः अखंडोपाधिः। यथा भावत्वं, भावत्वम् अस्ति, भावत्वं तद्धि अभावत्व विरोधी कश्चित् धर्मः अस्ति। तस्य पशुत्वादिवत् भावत्वम् अंशतो विभक्तुं न शक्यते, जातेः अपि अंश विभागो नास्ति। तस्मात् जातिः अथ च अखंडोपाधिः इत्यनयोः मध्ये एकत्वमेव अस्ति। जातिः अपि एका भवति, अखंडोपाधिः अपि एकः एव भवति। किंतु तयोः मध्ये भेदः कः अस्ति तर्हि जातिः समवायेन तिष्ठति, अखंडोपाधिः स्वरूपेण तिष्ठति। अयमेव भेदः अस्ति, संबंधकृतः एव भेदः अस्ति। अन्यथा तु जातिः अथ च अखंडोपाधि इत्यनयोः मध्ये ऐक्यमेव अस्ति। अपि एवं च अस्माभिः वैयाकरणैः कर्तृत्वम् अखंडोपाधि रूपम् अस्ति इति उच्यते। कर्तृत्वं किम् अस्ति? अखंडोपाधि रूपम्। तर्हि अखंडोपाधि रूपं यद् भवति तद् एकमेव भवति, नाना न भवति। तर्हि कर्तृत्वमपि एकमेव अस्ति। तस्मात् तच्च अस्माभिः अंगीक्रियते।
नैयायिकैः यथा उक्तं तदा तदरीत्या पश्यामः चेत् कर्तृत्वं नाम कृतिः भवितुम् अर्हति, किन्तु अस्माभिः वैयाकरणैः एवम् उच्यते कर्तृत्वम् अखण्डोपाधिरूपम् अस्ति। अतः एकमेव तदस्ति, तस्मात् नाना शक्यतावच्छेदक कल्पना अस्माभिः वैयाकरणैः अपि कर्तव्या न भवति। अतः वयं तिङाम् आश्रये एव शक्तिं स्वीकुर्मः, न तु कृतौ फले च। गौरवमपि अस्माकं मते नास्ति। भवद्भिः स्वबुद्ध्या तत्र गौरवं वैयाकरणानां मते दर्शितमस्ति, किन्तु अस्माकम् एवं विचारः अस्ति, एवम् अस्माकं सिद्धान्तः अस्ति। अतः तत्र विवादस्य अवसरः एव नास्ति। अधुना वैयाकरणाः कर्तृत्वम् अखण्डोपाधिरूपम् अस्ति इति प्रतिपादयन्ति चेत् ते प्रतिपादयन्ति, तेषाम् एवं मतमस्ति, तच्च वक्तुं शक्यते। यतोहि यथा पश्यन्तु, आकाशः नैयायिकानां मते नित्यः अस्ति, नित्यः अस्ति न वा? अस्ति। किन्तु वेदान्तनये अनित्यः अनित्यः अस्ति। तथैव नैयायिकानां मते कर्तृत्वं भवतु नाम कृतिरूपं, किन्तु अस्माकं मते तु तद् अखण्डोपाधिरूपम् अस्ति। अतः न नानात्वम्। तच्च एवं भेदः सिद्धांत भेदेन भवितुम् अर्हति। अस्माभिः कर्तृत्वम् अखण्डोपाधिरूपम् अङ्गीक्रियते, कृतिरूपं कर्तृत्वम् इति अस्माभिः नोच्यते। अतः वैयाकरणानां मते गौरवं नास्ति। आश्रये तु तिङः स्मृताः। इदम् अवगतम्? अवगतम्। कस्यचित् प्रश्नः अस्ति वा? अखण्डोपाधि सखण्डोपाधि इदम् अवगतम्। तस्मिन् ग्रन्थे सरलया रीत्या एव लिखितमस्ति। एवं तर्हि एवं विचारः अस्ति। अधुना भट्टोजी दीक्षितैः प्रोक्तम् आश्रये तु तिङः स्मृताः इति। आश्रये इत्युक्ते फलाश्रये कर्तरि, व्यापाराश्रये कर्मणि च तिङः स्मृताः। किन्तु फलव्यापारयोः धातुः इत्यपि तैः उक्तम्। अधुना फलम् अर्थः अस्ति, व्यापारः च धातूनाम् अर्थः अस्ति इत्यत्र किमपि प्रमाणं न दर्शितं, केवलं मुखेन उक्तम् अस्ति। अग्रे तत्र प्रमाणं दर्शयिष्यति। तथैव अधुना अत्र प्रमाण विषये कश्चित् प्रश्नः अस्ति। ननु अनयोः आख्यातार्थत्वे किं मानम्? कर्ता तिङर्थः अस्ति, कर्म तिङर्थः अस्ति इत्यत्र किं प्रमाणम्? प्रमाणं वक्तव्यम्। तर्हि वस्तुतः प्रमाणं तु अस्माकं मते तु सूत्रमस्त्येव। लः कर्मणि च भावे च कर्मकेभ्यः। किं सूत्रमस्ति? लः कर्मणि भावे च कर्मकेभ्यः। लः कर्मणि च भावे च कर्मकेभ्यः। तस्य अर्थः अस्ति लकाराः सकर्मकेभ्यः धातुभ्यः कर्तरि कर्मणि च भवन्ति, अकर्मकेभ्यः धातुभ्यः भावे कर्तरि च भवन्ति। तस्मात् लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रम् एव प्रमाणमस्ति यत् तिङां कर्तार्थः अस्ति, कर्म अर्थः अस्ति, भावश्च अर्थः अस्ति। किन्तु कश्चित् विस्तारः अत्र वक्तव्यः अस्ति, अतः आदौ भिन्नं वदति। ननु अनयोः आख्यातार्थत्वे किं मानम्? तर्हि कश्चित् उत्तरं ददाति, प्रतीतिः एव प्रमाणम् अस्ति। किं प्रमाणम् अस्ति?
प्रतीतिः प्रतीतिः। यथा पचति इत्यत्र कर्तुः प्रतीतिः भवति न वा? भवति पच्यते इत्यत्र कर्मणः प्रतीतिः भवति न वा? भवति तस्मात् प्रतीतिः प्रमाणम्। अर्थसंग्रहः भवद्भिः पठितः स्यात्। तत्र किं लिखितमस्ति? यद् यस्मात् शब्दात् नियमतः प्रतीयते तत् तच्छब्दवाच्यं। यथा गो शब्दस्य गोत्वम्। यस्य अर्थस्य यस्मात् शब्दात् प्रतीतिः भवति तस्य शब्दस्य सः अर्थः भवति। आख्यातात् कर्तुः प्रतीतिः भवति, कर्मणः च प्रतीतिः भवति। अतः आख्यातस्य अर्थः कर्ता अस्ति अथ च कर्म अस्ति। तस्मात् प्रतीतिः एव प्रमाणम् अस्ति। यत् यद् बोधकं तत् तदर्थकम् इति नियमात् आख्यातजन्य कर्तृकर्म प्रतीतिः एव प्रमाणम् अस्ति। कर्तृकर्मणोः आख्यातार्थत्वे तयोः प्रतीतिः एव प्रमाणम् अस्ति। किं प्रमाणम् अस्ति? प्रतीतिः प्रतीतिः एव प्रमाणम् अस्ति इति उत्तरं दत्तम्। अनयोः आख्यातार्थत्वे किं मानम् इत्यस्य इदम् उत्तरं दत्तम्। अधुना तत्र प्रश्नः अस्ति। नैयायिकाः अथ च मीमांसकाः अत्र वदन्ति यतोहि मीमांसकानां मते अपि आख्यातस्य कर्ता अर्थः नास्ति। मीमांसकानां मते आख्यातस्य अर्थः अस्ति भावना। नैयायिकानां मते आख्यातस्य अर्थः अस्ति कृतिः। अतः उभाभ्यामपि अत्र उत्तरं प्रदीयते यत् प्रतीतिः प्रमाणं भवितुं नार्हति। प्रतीतिः कुतः? भवद्भिः उक्तं प्रतीतिः, किन्तु प्रतीतेः उपपत्तिस्तु अन्यथा अपि भवितुम् अर्हति। प्रतीतेः आक्षेपात् लक्षणया प्रथमान्त पदाद् वा संभवात्। ते वदन्ति कर्तुः प्रतीतिः आक्षेपादपि भवितुम् अर्हति, लक्षणया वा भवितुम् अर्हति, अथवा प्रथमान्त पदाद् वा कर्तुः कर्मणः वा प्रतीतिः भवितुम् अर्हति। तस्मात् प्रतीतिः प्रमाणम् अस्ति इति वक्तुं न शक्यते। गंगायां घोषः इत्यत्र गंगापदात् तटस्य प्रतीतिः भवति न वा? भवति। तर्हि केन सह गंगापदस्य शक्यः अस्ति? नास्ति, लक्ष्यः। लक्ष्यः अस्ति। तस्मात् प्रतीतिः अस्ति, अतः तिङामर्थः आश्रयः इति वक्तुं न शक्यते। यतोहि कर्तुः कर्मणः वा प्रतीतिः अन्यथापि भवितुम् अर्हति। मीमांसकाः वदन्ति आक्षेपात् कर्तुः प्रतीतिः अत्र भवति। तिङः वाच्यः अत्र कर्ता नास्ति, अपितु आक्षेपात् कर्तुः भानम् अत्र भवति। अतः कर्ता अत्र आक्षेपलभ्यः अर्थः अस्ति, तिङः वाच्यः अर्थः नास्ति। कथं तर्हि? मीमांसकानां मते आक्षेपः इत्यस्य अर्थः भवति अनुपपत्तिः, अर्थापत्तिः इति यावत्। अर्थापत्ति प्रमाणेन कर्तुः प्रतीतिः भवति। पचति इत्यादौ कर्तुः या प्रतीतिः अस्ति सा प्रतीतिः तिङ्निष्ठ शक्त्या न भवति, अपितु अर्थापत्ति प्रमाणेन भवति। अवगतम्? यथा तेषाम् अयं प्रसिद्धः प्रयोगः अस्ति, पीनोऽयं देवदत्तः दिवा न भुङ्क्ते। पीनोऽयं देवदत्तः दिवा न भुङ्क्ते इति प्रयोगः अस्ति। तर्हि दिवा भुञ्जानस्य देवदत्तस्य यत् पीनत्वम् अस्ति तद् रात्रि भोजनं विना संभवति वा? न संभवति। न संभवति। किंतु एवं उक्तम् अस्ति पीनोऽयं देवदत्तः दिवा न भुङ्क्ते। तर्हि रात्रि भोजनस्य कल्पना अत्र क्रियते। क्रियते न वा? आम् क्रियते।
तथैव नैयायिकाः वदन्ति तिङ् प्रत्ययस्य अर्थः अस्ति कृतिः, मीमांसकाः वदन्ति तिङ् प्रत्ययस्य अर्थः अस्ति भावना। तत्र कृतिः वा भवेत् भावना वा भवेत्, आश्रयं विना कृतिः अपि न संभवति, भावना अपि न संभवति। भावना नाम व्यापारः, तर्हि व्यापारः आश्रयं विना संभवति वा? न संभवति। कृतिः कस्मिंश्चित् आश्रये एव तिष्ठति, तर्हि कृतिः आश्रयं विना संभवति न संभवति वा? न संभवति। तस्मात् पचति इत्यत्र तिङा प्रतीयमाना भावना कृतिः वा आश्रयं विना न संभवति। अतः तत्र दिवा भुञ्जान निष्ठ पीनत्वेन रात्रिभोजनस्य यथा कल्पना क्रियते तथैव भावनया आश्रयस्य कल्पना भवति एवं कृत्या आश्रयस्य कल्पना भवति। अनुपपद्यमानः यः अर्थः भवति तेन सोपपादकस्य कल्पना क्रियते। दिवा भुञ्जान निष्ठम यत् पीनत्वम् अस्ति तद रात्रि भोजनं विना संभवति वा? न संभवति। तस्मात् पीनत्वेन रात्रि भोजनस्य कल्पना तत्र क्रियते। अतः पीनोयं देवदत्तः दिवा न भुङ्क्ते इत्यत्र प्रतीयमानं रात्रि भोजनम् अर्थापत्ति प्रमाणगम्यम् अस्ति। केन गम्यम् अस्ति? अर्थापत्ति प्रमाणगम्यम्। तथैव पचति इत्यत्र प्रतीयमाना भावना अस्ति, अपि च कर्ता अपि प्रतीयमानः अस्ति, कर्तुः अपि प्रतीतिः भवति, किन्तु सः कर्ता अर्थापत्ति प्रमाणगम्यः अस्ति। किं गम्यः अस्ति? अर्थापत्ति प्रमाणगम्यम्। यतोहि भावना कर्तारं विना न संभवति, भावना आश्रयं विना न संभवति। तस्मात् भावनया स्वाश्रयस्य कल्पना क्रियते। एवं कृतिः अपि आश्रयं विना न संभवति। कृतिः अस्ति चेत् तत्र तस्याः आश्रयः अपि अवश्यं भवेत्। तस्मात् अर्थापत्ति प्रमाणेन अत्र कर्तुः प्रतीतिः भवति इति मीमांसकाः वदन्ति। ततश्च उत्तरं दत्तम् आसीत् प्रतीतिः प्रमाणम्। तर्हि प्रतीतिस्तु अर्थापत्ति प्रमाणेनापि भवितुम् अर्हति न वा? आम्। तस्मात् तत्र तिङः शक्तिः अस्ति इति वक्तुं प्रतीति मात्रेण तिङः कर्तरि शक्तिः अस्ति, कर्मणि वा शक्तिः अस्ति इति वक्तुं न शक्यते। अतः प्रतीतिः प्रमाणं भवितुं नार्हति। तस्मात् आक्षेपात् इत्यस्य आक्षेपः इत्यस्य अर्थः मीमांसक नये अस्ति अर्थापत्ति प्रमाणम्। नैयायिकानां मते आक्षेप पदस्य अर्थः अस्ति व्याप्ति ज्ञानम्, अर्थात अनुमानं प्रमाणम्। यतोहि नैयायिकैः तु अर्थापत्ति नाङ्गीक्रियते। अंगीक्रियते वा? अंगीक्रियते। तस्मात् नैयायिकाः अत्र अनुमानं कुर्वन्ति। तेषाम् अनुमानम् एवम् अस्ति, भावना क्वचिदाश्रिता गुणत्वात् रूपादिवत्। भावना क्वचिदाश्रिता गुणत्वात् रूपादिवत्। अत्र यत्र यत्र गुणत्वं भवति तत्र तत्र क्वचिद् आश्रितत्वं भवति। भावना अपि गुणः अस्ति, कृतिः अपि गुणः अस्ति, तस्मात् क्वचिद् आश्रिता स्यात्। अतः आश्रयस्य अत्र आक्षेपः कार्यः। एवं फलमपि क्वचिद् आश्रितं भवति न वा? भवति। तस्मात् वाच्या कृतिः अस्ति, आश्रयस्य प्रतीतिः अनुमानेन भवति। तथैव वाच्यं फलम् अस्ति, आश्रयस्य प्रतीतिः
अनुमानेन भवति। तस्मात् आश्रयः वाच्यः नास्ति। आश्रयस्य प्रतीतिः तिङ्पदनिष्ठ शक्त्या न भवति, अपितु आश्रयस्य प्रतीतिः अनुमानेन भवति इति नैयायिकाः वदन्ति। तस्मात् फलाश्रये व्यापाराश्रये च तिङां शक्तिः अस्ति इत्यत्र प्रतीतिः प्रमाणं भवितुं नार्हति। यतोहि प्रतीतिस्तु अन्येनापि प्रमाणेन भवितुम् अर्हति। अवगतम्? अवगतम्। अथवा लक्षणया ते वदन्ति यत् कृतौ शक्तिः अस्ति, आश्रये लक्षणा अस्ति। शक्तिः कुत्र अस्ति? कृतौ। कृतौ। आश्रयस्य प्रतीतिः कथं भवति? तर्हि लक्षणया भवति। तथैव शक्तिः अस्ति फले, फलाश्रयस्य प्रतीतिः कथं भवति? तर्हि लक्षणया भवति। एवं मीमांसकाः वदन्ति तिङां शक्तिस्तु भावनायाम् अस्ति, किन्तु आश्रयस्य प्रतीतिः लक्षणया भवति। अतः आश्रयस्य प्रतीतिः लक्षणया अपि भवितुम् अर्हति। अतः प्रतीतिः न मानम्। अथवा प्रथमान्त पदात् आश्रयस्य प्रतीतिः भवितुम् अर्हति। कस्मात् आश्रयस्य प्रतीतिः भवितुम् अर्हति? प्रथमान्त पदात्। चैत्रः गच्छति, अत्र आश्रयः कः अस्ति? चैत्रः। एवमेव तण्डुलः पच्यते इत्यत्र आश्रयः कः अस्ति? तण्डुलः। तण्डुलः। तस्मात् प्रथमान्त पदस्य यः अर्थः भवति स एव चैत्रः पचति इत्यादौ प्रथमान्त पदस्य अर्थः यः चैत्रः अस्ति स एव कृतेः आश्रयः अस्ति। तण्डुलः पच्यते इत्यत्र प्रथमान्त पदार्थः यः तण्डुलः अस्ति सः फलस्य आश्रयः अस्ति। तस्मात् आश्रय रूपः यः अर्थः अस्ति तस्य लाभः तु प्रथमान्त पदेन तत्र तत्र भवितुम् अर्हति। अतः आश्रयस्य प्रतीतिः भवति, अतः तिङाम् आश्रये शक्तिः स्वीकार्या इति वक्तुं न शक्यते। तर्हि एवं वैयाकरणेन उत्तरं दत्तं प्रतीतिः एव मानं, तदा एभिः उक्तं प्रतीति प्रमाणं भवितुं नार्हति। कुतः? प्रतीतेः लक्षणया आक्षेपात् प्रथमान्त पदात् वा संभवात्। तर्हि किं मानं? तर्हि वदति अत्रोच्यते लह कर्मणि च भावे च कर्मकेभ्यः इति सूत्रम् एव प्रमाणम् अस्ति। किं प्रमाणम् अस्ति? कर्मणि च भावे च कर्मकेभ्यः इति सूत्रम्। इदं सूत्रं वदति लकाराः सकर्मकेभ्यः धातुभ्यः कर्तरि कर्मणि च भवन्ति, अकर्मकेभ्यः धातुभ्यः कर्तरि भावे च भवन्ति। यद्यपि अस्मिन् सूत्रे कर्तरि इति पदं नास्ति, किन्तु कर्तरि कृत इत्यस्मात् सूत्रात् कर्तरि इति पदम् अनुवर्तते। तत्र एकं वाक्यं सकर्मक धातु विषयकं भवति, अपरं वाक्यं अकर्मक धातु विषयकं भवति। तेन सूत्रार्थः भवति सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च लकाराः भवन्ति, अकर्मकेभ्यः धातुभ्यः भावे कर्तरि च लकाराः भवन्ति। एवं च लकाराणाम् अर्थः कुत्रचित् कर्ता भवति, कुत्रचित् कर्म भवति, कुत्रचित् भावः भवति। तस्मात् इदं सूत्रमेव प्रमाणम् अस्ति। तर्हि अत्र कश्चित् वदति अनेन सूत्रेण तु लकाराणाम् अर्थाः सूचिताः न तु तिङाम् अर्थाः। अत्र तिङां विधानं तु अनेन सूत्रेण न क्रियते। केषां विधानं क्रियते? तर्हि लकाराणाम् अर्थाः अनेन सूत्रेण सूचिताः। अतः इदं सूत्रं लकाराणाम् अर्थ विषये प्रमाणं भवितुम् अर्हति, तिङाम् अर्थ विषये इदं सूत्रं प्रमाणं भवितुं नार्हति। तर्हि इति न वक्तव्यं। वस्तुतः लकाराः वाचकाः न सन्ति, यतोहि कुत्रापि लकाराणां प्रयोगः
न दृश्यते। प्रयोगस्तु तिङामेव भवति, श्रवणं तिङामेव भवति। तस्मात् बोधकता रूपा शक्तिः तिङक्षु एव अस्ति, किन्तु तिङां विधानं कुर्मः चेत् गौरवं स्यात्। अतः तिङ्निष्ठाया बोधकता रूपा शक्तिः अस्ति, सा तत्स्थानित्वेन कल्पिते लकारे अंगीकृत्य अनेन सूत्रेण लकाराणां विधानं क्रियते। तर्हि लकार माध्यमेन तिङां शक्तिः एव अनेन सूत्रेण उच्यते, लकाराणां शक्तिः अनेन नोच्यते, यतोहि लकाराणां तु प्रयोगः एव न भवति। तर्हि तेषां शक्तिकथनस्य कः अभिप्रायः, अर्थकथनस्य कः उपयोगः? किन्तु लकार माध्यमेन यदा अर्थनिर्वचनं क्रियते चेत् लाघवं भवति। अतः लकारद्वारा तिङाम् अर्थस्य निरूपणम् अनेन सूत्रेण कृतमस्ति, किन्तु ते अर्थाः तिङाम् एव सन्ति। यतोहि वैयाकरणानां मते आदेशाः एव वाचकाः भवन्ति, न तु स्थानिनः। स्थानिनः वाचकाः न भवन्ति, अपितु आदेशाः एव वाचकाः भवन्ति। तस्मात् कर्तृरूपः अर्थः, कर्मरूपः अर्थः अथवा भावरूपः अर्थः यः अस्ति सः अर्थः तिङाम् एव अस्ति। कर्तृबोधकः तिङ् एव अस्ति, कर्मबोधकः तिङ् एव अस्ति, भावबोधकः तिङ् एव अस्ति, किन्तु तिङ्निष्ठाया शक्ति अस्ति, सा लकारे अस्ति इति कल्पनां विधाय आचार्येण कर्मणि कर्तरि भावे च लकाराणां विधानं कृतम् अस्ति, किन्तु वस्तुतः ते अर्थाः तिङामेव भवन्ति। यथा उदाहरणं ददाति, नकार विसर्गादि निष्ठां कर्म करणादि बोधकता शक्तिम आदाय शशादि विधानवत्। रामान् पश्य, अत्र कर्मवाचकं किम् अस्ति? तुहिनः महोदय। रामान् पश्य इत्यत्र कर्मणः वाचकं किम्? रामान्। कः अस्ति कर्मवाचकः? वो सस् प्रत्ययः सस् प्रत्ययः नास्ति, नकारः अस्ति। सस् प्रत्ययस्य तु अत्र श्रवणमेव नास्ति, तस्मात् नकारः कर्मवाचकः अस्ति। एवमेव किमस्ति, रमाः नकारस्तु सस् प्रत्ययः प्रत्ययस्य स्थाने जातः। अतः सस् प्रत्ययः स्थानी अस्ति। अतः यद्यपि कर्मणि अस्माभिः सस् प्रत्ययस्य विधानं कृतम् अस्ति, द्वितीयायाः विधानं कर्मणि कृतं न वा? औट् सस्। मञ्जूषायाम् उक्तम् आदेशस्य वा स्थानिनः वा वाचकत्वम् इति अवश्यं कल्पना काल्पनिकम् अस्ति इति उक्तमस्ति, किन्तु तत्रापि कस्य वाचकत्वम् अङ्गीकर्तव्यं? तर्हि श्रूयमाणस्यैव वाचकत्वम् अङ्गीक्रियते। कस्य वाचकत्वम् अङ्गीक्रियते? श्रूयमाणस्य। तर्हि रामान् इत्यत्र श्रूयमाणः नकारः एव अस्ति, सश्रूयमाणः नास्ति। पुनः रमाः, रमा शब्दस्य द्वितीया बहुवचने किं रूपं भवति? रमाः। तत्र कर्मणः वाचकः कः अस्ति? विसर्गः। विसर्गः अस्ति। एवमेव रामेण, अत्र कर्मणः वाचकः कः? ण अस्ति। तस्मात् यद्यपि श्रूयमाणस्यैव वाचकत्वम् अस्माभिः क्रियते, कुतः? तर्हि भाष्यवचनम् अस्ति, उच्चरिताः एव बोधकाः भवन्ति न अनुच्चरिताः। यस्य उच्चारणं भवति स एव बोधकः भवति। कुत्रापि ससः वा टा प्रत्ययस्य वा कुत्रापि उच्चारणं वा श्रवणं वा न भवति। नकारस्य विसर्गस्य वा तत्र तत्र श्रवणं भवति। अतः तेषाम् एव वाचकत्वम् अङ्गीकर्तव्यम्। एवं च
यद्यपि कर्म बोधकता नकारे अस्ति, कुत्रचित् विसर्गे अस्ति, किंतु सा बोधकता ससादौ प्रकल्प्य तेषां कर्मणि करणे संप्रदाने वा विधानं तत्र तत्र कृतम् अस्ति। तथैव बोधकता यद्यपि तिङि एव अस्ति, पचति इत्यत्र कर्तृबोधकता ति इत्यत्र अस्ति, पच्यते इत्यत्र कर्मबोधकता ते इत्यत्र अस्ति, किंतु विधानं कस्य कृतं? कर्तरि लकारस्य कृतं। तर्हि कर्तृ ति निष्ठा या कर्तृबोधकता आसीत् सा लकारे अस्ति इति बुद्धौ संस्थाप्य कर्तरि लकारस्य विधानं कृतम् अस्ति। एवं कर्मणि लकारस्य विधानं कृतं, भावे लकारस्य विधानं कृतं। वस्तुतः इदं सूत्रं तिङामेव अर्थबोधकम् अस्ति, अर्थप्रत्यायकम् अस्ति। अतः लह कर्मणि च भावे च कर्मकेभ्यः इति सूत्रम् एव प्रमाणम् अस्ति यत् तिङां कर्ता अर्थः अस्ति, कर्म अर्थः अस्ति, भावश्च अर्थः अस्ति। व्याकरणं शक्तिग्राहकं भवति इति वैयाकरणाः तु अवश्यम् अङ्गीकुर्वन्ति, नैयायिकाः अपि स्वीकुर्वन्ति, मीमांसकाः अपि स्वीकुर्वन्ति। तस्मात् अस्य सूत्रस्य तथा इदं सूत्रं प्रमाणं भवितुं नार्हति इति केनापि वक्तुं न शक्यते। अतः तिङाम् आश्रयः अर्थः अस्ति इत्यत्र लह कर्मणि च भावे च कर्मकेभ्यः इति सूत्रम् एव मानम्। प्रतीतेः लक्षणया आक्षेपात् प्रथमान्त पदाद् वा संभवात् इति चेत् अत्र उच्यते लह कर्मणि च भावे च कर्मकेभ्यः इति सूत्रम् एव मानम्। अत्र हि चकारात् कर्तरीकृत इति सूत्रोक्तं कर्तरी इति अनुकृष्यते। बोधकता रूपां तिबादि शक्तिं तत् स्थानित्वेन कल्पिते लकारे प्रकल्प्य लकाराः कर्मणि कर्तरि चानेन विधीयन्ते। नकार विसर्गादि निष्ठां कर्म करणादि बोधकता शक्तिम आदाय शशादि विधानवत्। भवन्तः एवं मनसि स्थापयन्तु, आदेशाः एव वाचकाः भवन्ति, तत्रापि श्रूयमाणाः एव वाचकाः भवन्ति। तस्मात् येषां प्रयोगः भवति ते एव वाचकाः भवन्ति। लकाराणां कुत्रापि प्रयोगः न भवति। प्रयोगस्तु ति इत्यादि प्रत्ययानाम् एव भवति। तस्मात् तिपः अपि वाचकत्वं नास्ति, ति इत्यस्यैव वाचकत्वम् अस्ति। किन्तु ति इत्यस्य अर्थः सूत्रेण नोक्तः, सूत्रेण तु लकारस्य अर्थः उक्तः। तर्हि एवं वक्तव्यं, ति इत्यस्यैव अर्थः लकारेण प्रतिपादितः आचार्येण। कुतः तथा कृतं? तर्हि लाघवाय तथा कृतम् अस्ति, अन्यत् किमपि नास्ति। एवं वैयाकरणैः स्वपक्षे प्रमाणं दर्शितमस्ति। अत्रापि नैयायिकानां प्रश्नः अस्ति यत् भवद्भिः प्रोक्तं लह कर्मणि च भावे च कर्मकेभ्यः इति सूत्रं प्रमाणम् अस्ति, किन्तु तत् सूत्रं प्रमाणं भवितुं नार्हति। कुतः? लह कर्मणि च भावे च कर्मकेभ्यः इत्यस्मिन् सूत्रे अनुवृत्तमानं कर्तरि इति पदम् अथ च सूत्रस्थं कर्मणि इति पदं, तत्र कर्तुः कर्मणः वा बोधकं नास्ति, अपितु तत्र भाव प्रधान निर्देशः अस्ति। कः निर्देशः अस्ति? भाव प्रधान। तस्मात् कर्तरि काचित् शिवकुमारी काटुरी महोदया कमपि प्रश्नम् उक्तवती चैट् मध्ये। लुप्तेषु कथं कर्मादि वाचकता वक्तव्या? तर्हि तत्रापि शास्त्रमेव प्रमाणमस्ति। यः शिष्यते
सः लुप्यमानार्थाभिधायी। तर्हि तदेव आश्रित्य अस्माभिः तत्रापि अङ्गीकर्तव्यमिति वा? सत्यं सत्यं, यतोहि अधुना यद् अवशिष्टम् अस्ति तदेव वाचिकम्। तर्हि कर्तृकर्मणोः अथवा प्रातिपदिकार्थकर्मणोः कदाचित् संशयः अपि भवितुमर्हति खलु? संशयः सत्यं, संशयः इत्युक्ते यथा दधि आनय इति अथवा दधि अस्ति इति उच्यते, तत्र तु वस्तुतः प्रसङ्गादेव। प्रसङ्गात् अवगन्तव्यम्। अस्ति तर्हि तत्र तु द्वितीया नास्ति, यतोहि शास्त्रस्य स्मरणम् अपेक्षितम् अस्ति। एवमेवं। तस्मात् बहुषु स्थलेषु अस्माभिः भावप्रधान निर्देशः अस्ति इति उच्यते। यथा स्त्रियाम् इति सूत्रमस्ति न वा? तुहिनः अस्ति। तत्र स्त्रियाम् इत्यस्य अर्थः अग्रे लिख्यते स्त्रीत्वे। तथैव द्वेकयोः द्विवचनैकवचने तस्य अर्थे किं लिखितमस्ति? द्वित्वे द्विवचनं भवति, एकत्वे एकवचनं भवति, बहुषु बहुवचनं, बहुत्वे बहुवचनं भवति। तथैव नैयायिकाः वदन्ति अत्रापि भावप्रधान निर्देशः अस्ति। अस्य कर्तरि इत्यस्य अर्थः अस्ति कर्तृत्वे, कर्मणि इत्यस्य च अर्थः अस्ति कर्मत्वे। एवं च अस्य सूत्रस्य अर्थः अस्ति लकाराः सकर्मकेभ्यः धातुभ्यः कर्तृत्वे कर्मत्वे च भवन्ति, अकर्मकेभ्यः धातुभ्यः भावे कर्तृत्वे च भवन्ति। एवं अस्य सूत्रस्य अर्थः अस्ति। तत्र कर्तृत्वं किं? तर्हि ते स्वमतेन प्रतिपादयन्ति। कर्ता भवति कृतिमान्, तस्मात् कर्तृत्वं नाम कृतिः। कर्म भवति फलवत्, तस्मात् कर्मत्वं नाम फलम्। एवं च अस्य सूत्रस्य फलितार्थः अस्ति लकाराः सकर्मकेभ्यः धातुभ्यः कृतौ फले च भवन्ति, अकर्मकेभ्यः धातुभ्यः कृतौ भावे च भवन्ति इति अस्य सूत्रस्य अर्थः। एवं च अनेन सूत्रेण इदं सूचितं यल्लकारा तिङाम् अर्थः भवति कृतिः अथवा फलम्। तिङाम् अर्थः कर्ता भवति अथवा कर्म भवति इति अनेन सूत्रेण न सूचितं। तस्मात् इदमपि सूत्रं वैयाकरणानां मते प्रमाणं भवितुं नार्हति। वैयाकरणानां मतस्य साधकं भवितुं नार्हति इति तेषां प्रश्नः। न च सूत्रे कर्तृकर्मपदे कर्तृत्वकर्मत्वपरे तथा च कर्तृत्वं कृतिः कर्मत्वं च फलम् एव अर्थो अस्तु इति शङ्क्यम्। कर्तृत्वं कृतिः अस्ति, कर्मत्वं फलम् अस्ति इति शङ्का न कर्तव्या। कुतः? फलस्य धातुना लाभः संजातः न वा? कृतिः अपि वैयाकरणानां मते कृतिः अपि व्यापारे एव अन्तर्भवति। तस्मात् कृतेः अपि लाभः धातुना भवति, फलस्यापि लाभः धातुना भवति। तस्मात् कृतेः फलस्य च अन्यलभ्यत्वम् अस्ति, धातुलभ्यत्वम् अस्ति। अतः पुनः तस्मिन्नेव अर्थे लकारस्य पुनर्विधानं युक्तिसंगतं न भवति। तयोः धातुलभ्यत्वात् कृतिरूपस्य अर्थस्य फलरूपस्य अर्थस्य धातुना लाभः संजातः अस्ति। अतः पुनः तस्मिन्नेव अर्थे लकाराणां विधानम् अनर्थकम् अस्ति। तस्मात् आश्रये लकाराणां विधानं कृतम् अस्ति, कृतौ फले वा लकाराणां विधानं नास्ति। अतः अत्र कर्तृपदम् अत्र भावप्रधान निर्देशः नास्ति, अपितु धर्मी प्रधान निर्देशः एव अस्ति। कर्तरि इत्यस्य कर्तरि इत्येव अर्थः।
कर्मणि इत्यस्य कर्मणि इत्येव अर्थः अस्ति, कर्तृत्वे कर्मत्वे इति वा अर्थः नास्ति। न च सूत्रे कर्तृकर्मपदे कर्तृत्वकर्मत्वपरे तथा च कर्तृत्वं कृतिः कर्मत्वं च फलम् एव अर्थो अस्तु इति संख्यम्। कुतः? फलव्यापारयोः धातुलभ्यत्वेन लकारस्य पुनस्तत्र शक्तिकल्पना योगात् इति नैयायिकानां प्रश्नस्य उत्तरं दत्तम्। अग्रे अन्यानि अपि कारणानि वदिष्यति। पुनः कश्चित् प्रश्नः अस्ति, अथ दर्शनान्तरीयरीत्या व्यापारस्य धात्वर्थत्वाभावात् तत्र लकार विधिः स्यात् इति चेत् तर्हि कृतामपि कर्तृकर्मादिवाचित्वं न सिद्धेत्। कर्तरीकृत इति च लह कर्मणि इत्यनेन तुल्य योगक्षेमम्। पश्यन्तु, यदा भवन्तः व्युत्पत्तिवादं पठन्ति तत्र यदा द्वितीयार्थ विचारः अस्ति तत्र कर्मणि द्वितीया इति सूत्रम् अस्ति न तुहिनः? आम्। एतत् सूत्रानुसारं द्वितीयार्थः अपि आश्रयः अस्ति इति अस्माभिः वैयाकरणैः उच्यते। किन्तु मीमांसकाः वदन्ति द्वितीयार्थः वृत्तित्वम् अस्ति। किमस्ति? वृत्तित्वं। कुतः? फलं धातोः अर्थः अस्ति, पुनः आश्रयः तु ग्रामः एव अस्ति, ग्रामं गच्छति इत्यत्र वैयाकरणाः किं वदन्ति? ग्रामपदस्य अर्थः अस्ति ग्राम, अमुपदस्य अर्थः अस्ति आश्रयः। तत्र ग्रामस्य आश्रये अभेदेन अन्वयः, आश्रयस्य संयोग रूपे फले वृत्तित्व संबंधेन अन्वयः, ततश्च ग्रामाभिन्न आश्रय वृत्ति संयोगः एवं बोधः भवति। एतदपेक्षया ग्राम वृत्ति संयोगः इति उच्यते चेत् कश्चित् क्लेशः अस्ति वा? ग्रामाभिन्नाश्रय वृत्ति संयोगः पुनः ग्राम वृत्ति संयोगः, अनयोः मध्ये कश्चित् भेदः अस्ति वा? नास्ति। कश्चिदपि भेदः नास्ति। तस्मात् ते वदन्ति वृत्तित्वं द्वितीयार्थः। तस्मिन् वृत्तित्वे ग्रामस्य अन्वयः, वृत्तित्वस्य फले अन्वयः एवं च ग्राम वृत्ति संयोगः। पुनः अग्रे संपूर्णः बोधः भवति ग्राम वृत्ति संयोगानुकूल कृतिमान चैत्रादिः। एवं रीत्या बोधः भवति। अयमेव बोधः अनुभव सिद्धः अस्ति न वा? अस्ति। तस्मात् ते वदन्ति यत् द्वितीयार्थः वृत्तित्वम् अस्ति। एवं सर्वत्र तेषां मतभेदाः सन्ति। तर्हि अत्रापि पश्यन्तु, मीमांसकानां मते फलं धातूनाम् अर्थः अस्ति। धातूनाम् अर्थः कः अस्ति? फलं। तिङाम् अर्थः अस्ति भावना। पचति इत्यत्र पच धातोः अर्थः अस्ति विक्लित्ति रूपं फलं, तदनुकूला भावना तु तिपः अर्थः अस्ति। पच्यते इत्यत्रापि धातोः अर्थः फलमेव अस्ति। पुनः अत्र कर्म प्रत्ययः अस्ति पच्यते इत्यत्र, तर्हि तस्यापि फलम् अर्थः वा? तर्हि ते वदन्ति फलम् अर्थः नास्ति, अपि तु आश्रयत्वम् अर्थः। कः अर्थः? आश्रयत्वम्। यतोहि फलस्य लाभः तु धातुनः संजातः, तस्मात् पच्यते इत्यत्र कर्म प्रत्ययस्य अर्थः अस्ति आश्रयत्वम्। एवं ते प्रतिपादयन्ति मीमांसकाः। ततश्च भवन्तः चिन्तयन्तु, दर्शनान्तरीय रीत्या इत्युक्ते अन्यत् दर्शनं दर्शनान्तरम्, अन्यत् दर्शनं दर्शनान्तरम्। केन सूत्रेण समासः तुहिनः?
दर्शनान्तरम् इत्यत्र केन सूत्रेण समासः? का वदति? हाँ, मयूर व्यंसकादयश्च। तत्र तत्र लिखितमपि भवति। पुनः अयं तस्मात् परीक्षायां भवन्तः यदा साक्षात्कारार्थं गच्छन्ति चेत् एवं प्रश्नाः आचार्यैः क्रियन्ते। तस्मात् अन्यत् दर्शनं दर्शनान्तरं पुनः दर्शनान्तरस्य रीति एवं अग्रे अस्ति। तर्हि मीमांसा दर्शन दृष्ट्या व्यापारस्य धात्वर्थत्वं नास्ति। मीमांसकानां मते तु व्यापारः धात्वर्थः नास्ति, व्यापारः प्रत्ययार्थः अस्ति। तस्मात् व्यापारस्य धातुना लाभः भवति वा मीमांसा मते? न भवति। तर्हि व्यापारस्य अनन्यलभ्यत्वम् अस्ति, धातुलभ्यत्वं व्यापारस्य नास्ति। अतः व्यापारे लकाराणां विधानं भवति। एवं कर्म प्रत्ययः यत्र अस्ति तत्र लकाराणाम् अर्थः आश्रयत्वं भवति। एवमेव वयं चिन्तयामः तर्हि प्राचीन नैयायिकाः ये सन्ति तेषां मते धातूनाम् अर्थः व्यापारः अस्ति, फलं नास्ति। अतः तेषां मतेन वयं यदि चिन्तयामः तर्हि लकाराणां फले विधानम् अस्ति, यतोहि तेषां मते तु फलस्य अन्यलभ्यत्वं नास्ति। अतः दर्शनान्तरीय रीत्या इत्युक्ते मीमांसा दर्शन दृष्ट्या मीमांसकानां मते व्यापारस्य धात्वर्थत्वं नास्ति। अतः व्यापारस्य धातुना लाभः न भवति। ततश्च व्यापारः अनन्यलभ्यः अस्ति। अतः व्यापार रूपे कर्तृत्वे लकार विधिः भवति। का समस्या इति चेत् एवं प्रश्नः अस्ति चेत् सः तर्हि वैयाकरणः उत्तरं ददाति। तर्हि कृतामपि कर्तृकर्मादिवाचित्वं न सिद्धेत् भवद्भिः नैयायिकैः अथ च मीमांसकैः। कर्तरि विहितानां कृतां कर्तार्थः अंगीकृतः, कर्म विहितानां कृतां कर्मर्थः अंगीकृतः। यथा पाचकः देवदत्तः, पाचकः देवदत्तः इत्यत्र अडबुल प्रत्ययः अस्ति। तस्य कः अर्थः? तर्हि सर्वे वदन्ति आश्रयः अर्थः अथवा कृतिमान् इति अर्थः, भावनाश्रयः। पश्यन्तु, पाचकः इत्यत्र पच धातोः अर्थः अस्ति विक्लित्तिः मीमांसकानां मते। अवगतम्? अडबुल प्रत्ययस्य अर्थः कः? तर्हि भावनाश्रयः अर्थः। ततश्च पाचकः इत्यस्य अर्थः भवति विक्लित्यनुकूल भावनाश्रयः। कः अर्थः? विक्लित्यनुकूल भावनाश्रयः। पुनः देवदत्तः अस्ति, तर्हि तेन साकम् आश्रयस्य अभेदेन अन्वयः भवति। ततश्च पाचकः देवदत्तः इत्यत्र विक्लित्यनुकूल भावनाश्रया भिन्नः देवदत्तः इति बोधः मीमांसकैः अंगीक्रियते। पाचकः देवदत्तः इत्यस्य नैयायिकनये कः अर्थः? तर्हि नैयायिकानां मते धातूनाम् अर्थः फलमपि अस्ति, व्यापारः अपि अस्ति। अत्र कृत प्रत्ययस्य अर्थः अस्ति कृतिमत्। तर्हि पाचकः इत्यस्य नैयायिकानां मते अर्थः विक्लित्यनुकूल व्यापारानुकूल कृतिमान्। तस्य च देवदत्तेन साकम् अभेदेन अन्वयः। ततश्च विक्लित्यनुकूल व्यापारानुकूल कृतिमद् अभिन्नः देवदत्तः इति नैयायिकानां मते बोधः। तथैव
पश्यतु पक्वः तण्डुलः कः प्रयोगः अस्ति? पक्वः तण्डुलः। पक्वः इत्यत्र ता प्रत्ययः अस्ति, अस्ति न वा? अस्ति। तर्हि अत्र ता प्रत्ययस्य कः अर्थः? तर्हि सर्वेपि वदन्ति कर्मरूपः आश्रयः अर्थः। तेन महोदय हाँ कर्मरूप अर्थः कर्मरूप आश्रय अर्थ इत्यनयोः कः भेदः? अरे कर्म कर्म कोऽपि भेदः नास्ति। कर्म कर्म एव कर्म आश्रयः। इत्यर्थः। हाँ कर्म इत्यर्थः। कर्मरूपः आश्रयः इत्युक्ते आश्रयः इति उच्यते चेत् व्यापाराश्रयस्य प्रतीतिः भवितुमर्हति न वा? तस्मात् मया तथा उक्तम्। अवगतम्? आमाम्। तस्मात् पक्वः इत्यस्य अर्थः विक्लित्याश्रयः। तस्य तण्डुलेन साकम् अभेदेन अन्वयः, तेन विक्लित्याश्रया भिन्नः तण्डुलः इति बोधः। एवं च कृत प्रत्ययानां विधानं यत्र अस्ति तत्र कर्तृविहितानां कर्तरि एव शक्तिः अंगीकृता, कर्म विहितानां कर्मणि एव शक्तिः अंगीकृता। तत्र भाव प्रधान निर्देशः अस्ति इति केनापि नोक्तम्। किन्तु अस्मिन् सूत्रे कर्तरीकृत इत्यस्मादेव सूत्रात् कर्तरि इति पदम् आगच्छति। तत्र भवद्भिः उच्यते भाव प्रधान निर्देशः अस्ति, तर्हि इदं तु अर्धजर्तीयं भवति। तत्र कृत प्रत्यये अन्यथा प्रतिपादनं, तिङ् प्रत्यये अन्यथा प्रतिपादनं तद् न संभवति। यदि तिङां कर्तृवाचित्वं न स्यात्, कर्मवाचित्वं च न स्यात्, तर्हि कृतामपि न स्यात्। तर्हि कृतामपि कर्तृ कर्मादि वाचित्वं न सिद्धेत्। कुतः? कर्तरीकृत अथ च लह कर्मणि च भावे च कर्मकेभ्यः इत्यनयोः मध्ये तुल्य योगक्षेमम् अस्ति। किमस्ति? तुल्य योगक्षेमम्। क्षेमम् अस्ति। योगः इत्युक्ते किमुच्यते? सूत्रम्। सूत्रं न, तो गीतायां योगः अस्ति न वा? अस्ति। अप्राप्तस्य प्राप्तिः। हाँ योगक्षेमं वहाम्यहम्, अहम्। तद् सः योगः अत्र अस्ति। तर्हि अलब्धस्य लाभः योगः, पुनः लब्धस्य परिरक्षणं क्षेमः। क्षेमः। अत्र कर्तरीकृत इत्यस्मात् सूत्रात् कर्तरि इति पदम् अनुवर्तते। तत्र कर्तरि इति पदस्य आश्रयः अर्थः लब्धः अस्ति, लब्धः अस्ति न वा? अस्ति। अतः तस्य परिरक्षणम् अस्मिन् सूत्रे कर्तव्यम्। पुनः कृतस्थले ते भावनायाः आक्षेपात् प्रतीतिं स्वीकुर्वन्ति। कथं प्रतीतिं स्वीकुर्वन्ति? क्षम्यतां, किंचित् मया दोषः कृतः। एवमस्ति, पाचकः इत्यत्र मीमांसकानां मते पच धातोः अर्थः अस्ति फलम्, ळबुल् इत्यस्य अर्थः अस्ति आश्रयः, भावनायाः प्रतीतिः आक्षेपात् भवति। भावनायाः प्रतीतिः कथं भवति? आक्षेपात्। आक्षेपात् भवति। तथैव लह कर्मणि च भावे च कर्मकेभ्यः इत्यत्रापि तिङः अर्थः तु कर्ता अस्ति, आश्रयः अस्ति, भावना प्राप्ता नास्ति, तस्मात् अलब्धः अर्थः अस्ति, भावना रूपः अर्थः, तस्य लाभः आक्षेपात् कर्तव्यः। यथा कृतस्थले आक्षेपात् लाभः क्रियते तथैव तिङस्थले अपि भावनायाः आक्षेपात् लाभः कर्तव्यः। यतोहि अनयोः सूत्रयोः मध्ये तुल्य योगक्षेमम् अस्ति। तत्र यथा स्थितिः अस्ति तथैव अत्रापि स्थितिः अस्ति। अतः तत्र प्रत्ययस्य अर्थः आश्रयः स्वीकृतः, तस्मात् तत्रापि प्रत्ययस्य अर्थः आश्रयः भवति।
तत्र भावनायाः आक्षेपः कृतः, अतः अत्रापि भावनायाः आक्षेपः भवतु। वैपरीत्यं मास्तु, यतोहि तुल्ययोगक्षेमम् अस्ति। पुनः यदि कर्तरि इत्यस्य कर्तृत्वे इति अधिकारः अर्थः क्रियते चेत् शब्दाधिकारस्य आश्रयणं कर्तव्यं भविष्यति। किं भविष्यति? कर्तरीकृत इत्यत्र कर्तरि इत्यस्य कर्तरि इत्यर्थः, अत्र अनुवृत्ति क्रियते अत्र च कर्तृत्वम् इति अर्थः। तर्हि शब्दाधिकारस्य आश्रयणं कर्तव्यं स्यात् न वा? आम्। अतः भवन्मतं परस्परं विरुद्धमस्ति। एकत्र अन्यदुच्यते, अपरत्र अन्यदुच्यते। तस्मात् तथा भेदः मास्तु। कृतां यदि कर्तृकर्मवाचित्वम् अंगीक्रियते चेत् तिङामपि कर्तृकर्मादिवाचित्वं स्वीकुर्वन्तु। यदि तिङां न स्वीक्रियते चेत् कृतामपि न स्यात्। कुतः? यतोहि अर्धजर्तीयं स्यात् इति एकं, पुनः अन्यानि अपि कारणानि सन्ति, तानि अहं श्वः वदिष्यामि। किञ्चित् अधिकः कालः अङ्गीकृतः, यतोहि सम्पूर्णं धात्वर्थ प्रकरणं पाठनीयम् अस्ति इति मया मनसि स्थापितम् अस्ति। सम्पूर्णमेव वदिष्यामि, तस्मात् किञ्चित् अधिकम् अङ्गीकृतम्। तर्हि अस्तु, अत्रैव वयं विरमामः। सर्वेभ्यः परं मया स्लाइड् अवश्यं प्रदीयते, किन्तु अधुना प्रश्नपत्राणि आगमिष्यन्ति, तस्मात् महाराजैः निषेधः कृतः अस्ति। आदौ परीक्षादिकं भवतु, अनन्तरं सर्वेभ्यः प्रेषयन्तु इति कृत्वा अधुना न प्रेषितम्। अस्तु, तर्हि विरमामः। नमः सर्वेभ्यः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।